जलदश्यामाः सार्ङ्गज्याघातकर्कशाः त्रैलोक्यमण्डपस्तम्भाः चत्वारो हरिबाहवः। अद्य काव्यप्रकाशमाश्रित्य भट्टनायक सम्मतं रसस्वरूपं विचारणीयं वर्तते। पूर्वं दृष्टं यत् संकुकस्य मते सामाजिकैः नटे अनुमीयमानः रत्यादि भावः रसः वर्तते। यद्यपि नटे स रत्यादि भावः तत्रापि रामादीनां रत्यादि भावः न भवति, किन्तु सामाजिकाः स्ववासनया तत्र आरोप्य रामादि रत्यादि भावम् अनुमान्ति। एवं नटगतत्वेन अनुमीयमानः रामादि रत्यादि भावः आस्वाद्यमानत्वेन चर्व्यमानत्वेन रसशब्देन उक्तः। इत्थं नटरूपे पक्षे रामादि रत्यादीनाम् अनुमानं भवति। इत्थं रससूत्रे यः संयोग शब्दः वर्तते तस्यार्थः गम्य गमक भावः, ज्ञाप्य ज्ञापक भावः, साध्य साधन भावः वा भवति। निष्पत्ति शब्दस्य अर्थः अनुमितिः। विभावादिभिः रामादि रत्यादि भावस्य रसस्य अनुमितिः भवति। अनुमितिः निष्पत्ति शब्दस्य अर्थः वर्तते। शङ्कुकमतं यदि सूक्ष्मतया विचार्यते तर्हि नटे यः रत्यादिः प्रतीयते रामादीनां स वस्तुतः अनुकरण रूपः वर्तते। रामादीनां वास्तवः रत्यादि भावः तत्र न भवति। अतः रामादिगत रत्यादि भावानां प्रतिबिंबस्वरूपः नटेनुमीयमानः रत्यादि भावः वर्तते, न तो बिंबस्थानीयः। अतएव अभिनव भारत्याम् अनुकरण रूपः रसः इति प्रतिपादितम् अस्ति। अत्र दोषः भवति रामादिनिष्ठः रत्यादि भावः केनापि नानुभूतः। अतः तस्य अनुकरणं न संभवति। यह अर्थः या क्रिया वा पूर्वम् अनुभूता भवति तस्याः एव अनुकरणं भवति। केनचित् सुरां पिबन्
कश्चिद् यदा दृष्टः भवति तदा तस्य अनुकरणं सुरापानस्य अनुकरणं नारिकेल रसपानेन कर्तुं शक्यते। अतः माणिक्यचन्द्रः लिखति यत् किंचिद् हि प्रमाणेन उपलब्धं तदनुकरणम् इति वक्तुं शक्यम्। यथा एवमसौ सुरां पिबति सुरापानानुकरणत्वेन जलपानं प्रत्यक्षेक्षितं भाति। एवं नटगतत्वेनापि अभिनयात् पूर्वं रामादिरत्यादि नानुभूतम्। किंच अत्र रत्यादि रूपः रसः अनुमिति विषयः भवति। तत्रापि नटे या रतिः अनुमीयते, यह रत्यादि भावः अनुमीयते, स परस्य वर्तते, रामादेह वर्तते। पररतेः अनुमाने कश्चन चमत्कारः आनन्दः न भवति। पररति विषयानुमितिः न भोगजनिका क्वापि दृष्टा इति विवरणकारः वदति। किंच रसम अहम अनुमितवान् इत्याकारः अनुव्यवसायः रसानुमानानन्तरं न भवति, अपितु रसं साक्षात् करोमि, रसमहं साक्षात् कृतवान् इत्येतादृशः अनुव्यवसायः भवति। अतः अत्र द्वितीये व्याख्याने अरुचिः वर्तते। अतः भट्टनायकः रससूत्रस्य तृतीय व्याख्यानकर्ता रससूत्रम् एवं व्याख्याति। तत्र पूर्वं रसस्य उत्पत्तिः, अनुमितिः, अभिव्यक्तिश्च इति यत् पक्षत्रयं वर्तते तद् भट्टनायकेन समालोच्यते। भट्टलोल्लटेन विभावादिभिः रत्यादि रूपस्य रसस्य उत्पत्तिः रामादौ स्वीकृता। काव्यशब्देन रामादौ एव उत्पद्यमानः रत्यादि रूपः रसः बोध्यते इति मुख्यया वृत्त्या
रामादौ रत्यादि भाव रूपस्य रसस्य उत्पत्ति भवति इति भट्ट लोल्लटस्य मतम् आसीत्। किंतु शंकुक मते रामादिगत रत्यादि भावः नटे प्रतीयते, विभावादिभिः ज्ञाप्यते इति रत्यादि रूपस्य रसस्य रामादि रत्यादि रूपस्य रसस्य नटगतत्वेन प्रतीतिः अनुमिति रूपा प्रतीतिः श्री शंकुकेन उक्ता। रसस्य अभिव्यक्तिस्तु आनंदवर्धनेन पूर्वं प्रतिपादिता। ध्वन्यालोके रसः व्यङ्ग्य एव भवति इति प्रोक्तम्। आनंदवर्धनात् पश्चात् तनः यः वर्तते भट्टनायकः, स भट्टनायकः एतान् रसविषयकान् त्रीनपि वादान् निराकरोति। तदेव मम्मटेन अत्र सूच्यते रसः न प्रतीयते न उत्पद्यते न अभिव्यज्यते। तत्र रसः न प्रतीयते रामादि निष्ठ रत्यादि रूपः रसः न अनुमीयते इति तात्पर्यम् अस्ति। एवं रसः न उत्पद्यते, अनुकार्याः ये रामादयः सन्ति तत्र सीतादि विभावादिभिः रत्यादि रूपः रसः न जन्यते। स हि रत्यादिः लौकिकः वर्तते। किंच यदि अनुकार्यगतत्वेन रसस्य उत्पत्तिः स्वीक्रियते तर्हि रसस्य क्वचित् सुखरूपता क्वचित् दुःखरूपता च सिद्ध्यति। रतिः तु सुखस्वरूपा किंतु शोकः क्रोधश्च दुःखस्वरूपः भवति। अतः रसपदार्थे यत् सुखस्वरूपत्वं स्वीकृतं तस्य विरोधः भवति। एवं विभावादिना निमित्तेन यदि रसस्य उत्पत्तिः स्वीक्रियते तदा विभावादि रूप निमित्त कारण नाशेपि रसस्य प्रसंगः स्यात्। यतो हि यह घटादि रूपः पदार्थः उत्पद्यते स स्वनिमित्त कारणस्य दंडादेह नाशेपि तिष्ठति, घटस्य सत्ता भवति। तथैव विभावादयः
निमित्त कारणानि सन्ति तर्हि यदि विभावादिभिः उत्पन्नः सः रामादिगतः रत्यादि भावः स तु विभावादि नासेपि तिष्ठेत् किन्तु तथा न भवति। एवं भट्टनायकेन एवं च रसस्य अभिव्यक्तिः अपि न संभवति। अभिव्यक्तिः तस्य भवति यः पदार्थः पूर्वं सिद्धः भवति। यथा अंधकाराच्छन्ने प्रकोष्ठे घटः तिष्ठति, अंधकारवशात् स न प्रत्यक्षीक्रियते, किंतु यदा प्रदीपः आनीयते तर्हि अंधकार रूपावरणनाशे सति घटः प्रकाशते। एवं प्रदीपेन तस्य एव घटस्य अभिव्यक्तिः प्रकाशनं कृतं। यह घटः प्रदीप संयोगात् प्राक् अपि सिद्धः वर्तते। अतएव उक्तं सिद्धेर्थे व्यंजको मतः। सिद्धस्य ज्ञापकः हेतुः व्यंजकः। अतः पूर्वसिद्धत्वेन रसः न भवति। पूर्वं सिद्धः न भवति, तस्मात् कारणात् रसस्य अभिव्यक्तिः न भवति। एवं रसस्य न प्रतीतिः अर्थात् अनुमितिः भवति, नापि उत्पत्तिः भवति, नापि अभिव्यक्तिः भवति। एवं त्रयः पक्षाः ये सन्ति, प्रतीति उत्पत्ति अभिव्यक्ति रूपाः ये त्रयः पक्षाः एते सन्ति, तत्रापि प्रत्येकं विकल्पद्वयं संभवति। किम रसः सहृदयनिष्ठत्वेन प्रतीयते कि अहम मयि रसः वर्तते, अहम स्वनिष्ठं रसम् अनुभवामि, स्वनिष्ठं रत्यादि भावम् अनुभवामि। एवं भवति। सामाजिकः चिन्तयेत् अहम रसम् अनुभवामि, तो सामाजिकगतत्वेन किम रसः प्रतीयते, अथवा सामाजिके एव उत्पद्यते, सामाजिके एव व्यज्यते इति पक्षः भवति। तो भट्टनायकः वदति आत्मगतत्वेन रसस्य प्रतीतिः न भवति। आत्मगतत्वेन इत्यत्र सहृदयात्मगतत्वेन इत्यर्थः। सहृदयस्य रत्यादि भावेन सह संबंधः अत्र न प्रतीयते। अहम रतिम् अनुभवामि, मदीया इयं रतिः इत्याकारः अनुभवः रसास्वाद काले न भवति। स्वगतां रतिम्यहम् अनुमिनोमि, मयि रतिः उत्पन्ना या मन्निष्ठा रतिः अभिव्यक्ता, एतादृशी प्रतीतिः न भवति। एवं आत्मगतत्वेन न रसस्य
प्रतीति न उत्पत्ति न अभिव्यक्तिश्च भवति। पुनश्च ताटस्थ्येन यदि रसस्य प्रतीति उत्पत्ति अभिव्यक्ति वा स्वीक्रियते तदा रसे आस्वाद्यतायाः अभावः भवेत्। अत्र ताटस्थ्येन इति प्रयुक्तं वर्तते। अत्र तटस्थ शब्देन सहृदयात् भिन्नः अन्यः अनुकर्ता अनुकार्यश्च ग्राह्यः। तर्हि शंकुकेन उक्तं यत् अनुकर्तरि नटे रसः प्रतीयते, रत्यादि रूपः रसः अनुमीयते। तन्नटगतत्वेन रसस्य प्रतीतिः न स्वीकर्तुं शक्यते यदि सहृदयस्य तत्र रत्यादि भावे लेशतोपि संबंधः न भवेत्, तदा परकीयत्वेन रसे आस्वादजनकता आनंदजनकता आनंद रूपता न स्यात्। यथा परकीयं वस्तु यत्र स्वत्वं न प्रतीयते तद आह्लादकं न भवति। काव्यात् नाट्याच्च ये रत्यादयः भावाः अनुभूयन्ते प्रतीयन्ते ते रामगतत्वेन प्रतीयन्ते नटगतत्वेन वा प्रतीयन्ते इति वक्तुं न शक्यते। तत्र रत्यादि भावेषु सहृदयैः आस्वाद्यत्वस्य अभावेन रसपदवाच्यत्वं न स्यात्, रसपदबोध्यत्वं न भवेत्। इत्थं सहृदय भिन्नगतत्वेन रसस्य प्रतीतिः उत्पत्तिः अभिव्यक्तिश्च इति त्रयं भट्टनायकेन खण्ड्यते। एवं च आत्मगतत्वेन अपि रसस्य प्रतीतिः उत्पत्तिः अभिव्यक्तिश्च इति पक्षत्रयं निराक्रियते। तदेव उक्तं न ताटस्थ्येन नात्मगतत्वेन रसः प्रतीयते न उत्पद्यते नाभिव्यज्यते च। तर्हि किं भवति? भट्टनायकः काव्ये त्रीन् व्यापारान् स्वीकरोति। ते व्यापाराः सन्ति अभिधा लक्षणा, अभिधा भावकत्वं भोजकत्वं च। तत्र अभिधा व्यापारेण रामादि पदार्थैः अभिधा व्यापारेण रामादि पदानि रामत्वादि धर्म विशेष विशिष्टान रामादीन पदार्थान
प्रतिपादयन्ति। काव्ये शकुन्तला शब्दः सीता शब्दः प्रयुक्तः भवति, अतः शकुन्तला सीता प्रभृतिभिः शब्दैः सीतात्व शकुन्तलात्वादि धर्म विशिष्टाः नायिकाः उपस्थाप्यन्ते। यतो हि सीतादि शब्दानां सीतात्वादि विशिष्टे एव शक्तिः अस्ति। एवं अभिधा सर्वान् पदार्थान् धर्म विशेषवत्वेन उपस्थाप्य विरता भवति। तदनन्तरं भावकत्व व्यापारः आगच्छति, यस्य साधारणीकरणम् अपि एकं नाम वर्तते। तेन प्रतीताः ये सीतादयः पदार्थाः सन्ति, तत्र सहृदय संबंध विरोधिनः धर्माः सीतात्वादयः सन्ति। सीतायां हि राम संबंधित्वं वर्तते, सीतात्वं वर्तते, लवकुश मातृत्वं वर्तते। एते विशेष धर्माः सन्ति। किंतु तत्र स्त्रीत्वम् अपि वर्तते, कांतात्वं वर्तते। अतः साधारणीकरण व्यापारेण, भावकत्व व्यापारेण कांतात्वादि साधारण धर्मेण ते विभावादयः पदार्थाः उपस्थाप्यन्ते। अतः साधारणीकृतैः विभावादिभिः सहृदयस्य संबंधः भवति। साधारणीकृताः ये पदार्थाः भवन्ति, तत्र स्वस्यापि संबंधः भवति, परस्यापि संबंधः भवति। ममैव इदम् इति वक्तुं न शक्यते, एवं परस्य एव इदम् इत्यपि वक्तुं न शक्यते। एवं भावकत्व व्यापारेण यस्य साधारणीकरणम् अपरम नाम वर्तते, तेन साधारणीकृताः विभावादयः उपस्थाप्यन्ते, बोध्यन्ते। न केवलं विभावादीनामेव साधारणीकरणं भवति, केवलाः विभावादयः एव साधारण्येन उपस्थाप्यन्ते इति वक्तुं न शक्यते। अपितु रत्यादयः अपि साधारणीकृताः भवन्ति। काव्यनाट्याभ्यां ये बोध्यमानाः विभावादयः सन्ति, ते साधारणीकृताः भवन्ति एव। एवं प्रतीयमानाः ये रत्यादयः, तत्रापि कस्यचित् व्यक्ति विशेषस्य संबंधः न स्वीक्रियते, अपितु साधारणत्वेन समेषां तत्र संबंधः भवति। इत्थं विभावादौ रत्यादौ च साधारण्येन सहृदयस्यापि तत्र संबंधः भवति।
अतः अत्र उक्तम् अत्र मतेपि स्थायी भावः एव रसः वर्तते, किंतु सस्थायी भावः कीदृशः तर्हि उच्यते भाव्यमानः। यह स्थायी भावः भाव्यमानः भवति, भावनया बोध्यमानः भावना विषयताम् आपन्नः भवति, साधारण्येन ज्ञायमानः भवति। केन तर्हि भावकत्व व्यापारेण भाव्यमानः स भवति इति उक्तम्। भावकत्व व्यापारः कः वर्तते तर्हि विभावादि साधारणीकरणात्मना विभावादीनां शकुन्तलादीनां साधारणीकरणं शकुन्तलात्वादि धर्म विशेषापसारणेन साधारण कांतात्वादि धर्मेण उपस्थापनम एव साधारणीकरणम अस्ति। तो विभावादीनां साधारणीकरणं वर्तते आत्मा स्वरूपं यस्य तेन भावकत्व व्यापारेण अयं भाव्यमानः भवति। स्थायी भावः अयं व्यापारः कीदृशः वर्तते, द्वितीयः वर्तते, भिन्नः वर्तते। द्वितीयेन कस्मात् अत्र भेदः वर्तते तो अभिधातः अभिधा प्रतियोगिक भेदवान अयं वर्तते व्यापारः। अभिधातः यह द्वितीयः वर्तते भिन्नः विभावादि साधारणीकरण स्वरूपः भावकत्व व्यापारः तेन भाव्यमानः भावनायाः विषयीक्रियमाणः स्थायी भावः यह वर्तते स एव रसपदेन उच्यते। किंतु इदानीं स स्थायी भावः रसपदेन वक्तुं न शक्यते। यदा स भोजकत्व व्यापारस्य विषयः भवति तदा स रसपदेन वक्तुं शक्यते। भावनायाः विषयाः ये भवन्ति रत्यादयः निर्वेदादयः ते भावपदेन उच्यन्ते। किंतु भावना विषयताम् अतीत्य ये वर्तमानाः भवन्ति ये ततोपि भिन्नेन ज्ञान विशेषेण विषयी क्रियन्ते ते एव रसपदेन वक्तुं शक्यन्ते। अतएव उक्तम् अस्ति तद्भाव भावित विभाव विभाव्यमानः यो भाव्यते मनसि भावनया स भावः यो भावना पथमतीत्य विवर्तमानः साक्षात्कृतः हृदि परम स्वदते रसोऽसौ। इत्थं
अत्र उक्तम वर्तते यह भावना पथम अतीत्य वर्तते। तो भावनातः भावना विषयताम अतीत्य यह स्थायी भावः स एव रसः अस्ति तर्हि स स्थायी भावः कस्य विषयः? तर्हि भट्टनायकेन उच्यते स विषयः वर्तते, स व्यापारः वर्तते, ज्ञानस्वरूपः स अस्ति भोजकत्व व्यापारः। यह साक्षात्कार रूपः भवति। भावकत्व व्यापारः साधारणीकरण व्यापारः वा तावतः सर्वान् विघ्नान् दूरीकरोति यावन्तः रस साक्षात्कारे विघ्नम् उत्पादयन्ति। तत्र चित्ते रजोगुणः यः वर्तते एवं च तमोगुणः यः वर्तते तस्य तिरोभावः अपि भावकत्व व्यापारेण संभवति। अतः उक्तम् अतश्चित्तस्य रजस्तमस्तिरो भावः भावकत्वम्। आस्वाद प्रतिकूल वस्तु तिरो भावेन तदनुकूल प्रतिसंधानम तत्र फलम भवति। एवं भावकत्व व्यापारेण रस विरोधी परिहारः विधीयते। चित्ते त्रिगुणात्मके चित्ते रजसः तमसश्च तिरोभावः यदा भवति तदा एका संविद एकः साक्षात्कारः साक्षात्कारात्मिका चित्तवृत्ति ही उदेति। अतएव अग्रे उच्यते भाव्यमानः स्थायी भोगेन भुज्यते। भोगेन साक्षात्कारेण भोजकत्वम् अपि उच्यते। भोजकत्वेन भुज्यते विषयी क्रियते। साधारणीकृतः स्थायी भावः भोगस्य विषयः भवति। भोगात्मकः यः साक्षात्कारः एव स वर्तते। तेन स विषयी क्रियते। यदा भोगेन विषयी क्रियमानता विषयता भोग विषयता यदा आगच्छति स्थायिनी तदा तत्र रसपदस्य प्रयोगः भवति। रसपदस्य तत्र प्रयोगः कृतः। तर्हि भोगः स कीदृशः वर्तते? तर्हि उक्तं सत्तोद्रेक प्रकाशानंद मय संविद विश्रांति सतत्वेन भोगेन भुज्यते। रजसः तमसश्च प्रभावे भावकत्व व्यापारेण निरस्ते सति
सत्वगुणस्य यः भवति उद्रेकः चित्ते प्रादुर्भावः रजस्तमसी अभिभूय सत्वस्य यः भवति प्रादुर्भावः तेन सत्वोद्रेकेन रजस्तमसोः विलयेन प्रकाशा या प्रकाशते आविर्भवति सा प्रकाशा या वर्तते प्रकाशस्वरूपा अथवा सत्वोद्रेकेन यः वर्तते प्रकाशः आविर्भावः तर्हि सत्वोद्रेकेन या प्रकाशते आविर्भवति या आनंदमयी संवित् आनंद स्वरूपा संवित् मने आनंद स्वरूपम ज्ञानम तस्य आनंदमय्याः संविदः विश्रांतिः। तो संविदः ज्ञानस्य विश्रांतिः का वर्तते तर्हि उच्यते ईसा जाय आनंदमयी संवित् सत्वोद्रेकेन प्रकाशते सा आनंदमयी संवित् आनंद भिन्नम स्वरूपम विहाय अन्यम कमपि विषयम न करोति स्वस्मिन्नेव एषा विश्रांता स्वस्यामेव एषा विश्रांता भवति। तो स्वप्रकाशानंदः यः वर्तते संवित् तद विश्रांति आनंदात्म भिन्न वस्त्वगोचरत्वम् आनंदात् भिन्नम यद वस्तु वर्तते तत् अगोचरत्वम् एव अत्र विश्रांति भवति। तो या संवित् स्वस्यामेव विश्रांता भवति सत्वोद्रेकेन आनंदात्मनि एव या विश्रांता भवति तत्सतत्वेन तस्याः सतत्वः वर्तते भोगः समानं तत्त्वं स्वरूपं यस्य सः तत्सतत्वः। तो या संवित् आत्मनि एव विश्रांता भवति या आनंदमयी संवित् स्वस्यामेव विश्रांता भवति अन्यम कमपि पदार्थम विषयी न करोति यत्र वेद्यस्य उपरागः न भवति। तो वेद्योपराग रहिता या संवित् वर्तते यद् ज्ञानं वर्तते तत् स्वस्मिन्नेव ज्ञानं विश्रांतं भवति। अत्र तु यः भोगः वर्तते अत्र यः साक्षात्कारः अत्र या संवित् उदेति सा स्वरूप विश्रांत वेद्योपराग रहित
संवित सदृशी अस्ति यतो हि यत्र विभावादयः रत्यादयः विषयीक्रियन्ते एवं आनंदात्मिकया संवित्या संविदा विषयीक्रियमाणः यः भवति स्थायी भावः स रसः उच्यते। एतादृशेन भोगेन भुज्यमानता एतादृशस्य भोगस्य विषयता यत्र भवति तेन भोगेन। अतएव रूय्यकः संकेत व्याख्यायां लिखति भोगश्च अत्र परानंदा स्वादात्मा लोकोत्तरा स्वाद स्वरूपः अत्र भोगः वर्तते। परमात्मानंदा स्वादात्मा यह भोगः भवति विद्योपराग शून्यस्य ज्ञानस्य या दशा वर्तते तादृशः भोगस्तु योगिगतः। अयं तु ब्रह्मास्वाद सन्निकृष्टः वर्तते। एवं भोगेन इति भोगपदयेन यह साक्षात्कार रूपः भोजकत्व रूपः यह व्यापारः उक्तः यह ज्ञानात्मकः वर्तते तस्य स्वरूपम् उक्तं सत्वोद्रेक प्रकाशानंदमय संविद विश्रांति सतत्वेन इति। तो एतादृशेन भोजकत्व व्यापारेण विषयीक्रियमाणः स्थायी भावः रसः उच्यते। इत्थं भट्टनायकेन काव्ये त्रयः व्यापाराः स्वीकृताः। अभिधा व्यापारः यस्य विषयः भवति वाच्यार्थः। द्वितीयः वर्तते भावकत्व व्यापारः। अयं रसभावनाख्यः अस्ति। इस व्यापारः यस्य विषयः वर्तते यस्य कार्यं वर्तते साधारण्येन उपस्थापनम्। साधारणीकृताः विभावादयः अस्य विषयाः भवन्ति। तृतीयः व्यापारश्च वर्तते भोजकत्व व्यापारः भोगकृत्व व्यापारः यस्य विषयः रत्यादि रूपः भवति। अयं भोगः भोजकत्वं भावनातः भिन्नं ज्ञानं साक्षात्कार रूपं ज्ञानं वर्तते इति व्यापारत्रयं स्वीकृतम्।
तत्र भोजकत्व व्यापारस्य वस्तुतः विषयः सहृदयः भवति सत्वोद्रेकेन स्वयं प्रकाशिता या आनंदमयी संविद भवति तस्याः विश्रान्तेः या वर्तते तत्तुल्यः यः अयं वर्तते भोगः तस्य प्रादुर्भावः सहृदये भवति। अतएव उक्तम् एतेन काव्ये व्यापारात् त्रयम् रससहृदय विषयम् अभिधा भावना भोगात्मकम् इति। इत्थं भट्टनायक मतेन अभिधया धर्म विशेषेण उपस्थाप्यमानैः विभावादिभिः किंच पुनश्च भावकत्व व्यापारेण कांतात्वादि धर्म सामान्येन उपस्थाप्यमानै विभावादिभिः भाव्यमानः तादृशेन भोजकत्व व्यापारेण साक्षात् क्रियमाणः स्थायी भावः रसः वर्तते इति भट्टनायकस्य अभिप्रायः अस्ति। एवं विभावानुभाव व्यभिचारी संयोगात् इत्यत्र संयोग पदार्थः भाव्य भावक भावः यस्य पर्यवसानं भोज्य भोजक भावे भवति अतः भोज्य भोजक भावः पर्यवसितः संबंधः वर्तते। निष्पत्ति शब्दस्य अर्थः वर्तते भुक्तिः रसस्य साधारणीकृतस्य रत्यादि रूपस्य स्थायी भावस्य भुक्ति भवति भोगात्मकेन साक्षात्कारेण विषयीकरणं भवति विषयीकृतिः तर्हि निष्पत्ति शब्दस्य अर्थः भुक्तिः वर्तते। अस्मिन् मते भावकत्व नामकस्य एवं भोजकत्व नामकस्य अप्रसिद्धस्य व्यापारस्य कल्पनमेव अरुचिः वर्तते दोषः वर्तते। तस्मात् अभिनवगुप्तस्य चतुर्थं मतम् अग्रे मम्मटः उपस्थापयति।